तृतीयोऽध्यायः ध्यानम् ओम् उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्देरविन्दस्थितां वंदे अरविंद स्थिताम्। ओम ऋषिरुवाच निहन्यमानं तत्सैन्यं अवलोक्य महासुरः सेनानीः चिक्षुरः कोपाद्ययौ योत्थुमदाम्बिकां सदेवीं शरवर्षेण ववर्ष समरेसुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शिरोत्करान् जघान तुरगान् बाणैः यन्तारं चैव वाजिनां चिच्छेद च धनुःसद्यो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमासुगैः सच्छिन्नधन्वा विरथो हतास्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधुरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह सोलं सकोपादरुणलोचनः चिक्षेप च ततः तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभी रविबिम्बमिवाम्बरात् दृष्ट्वा तदापतत्सोलं देवीसोलममुञ्चत तत्सोलं शतधा तेन नेतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढः चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भौमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेपचामरसोलं बाणैः तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैः त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युधातेति संरब्धौ प्रहारैः अतिदारुणैः ततोत् वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्च रणे देव्या शिला वृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैः सोर्णयामासचोद्धतं बाष्कलम्भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्य मुग्रवीर्यञ्च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघानपरमेश्वरी बिडालस्याशिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखञ्चोभौ शरैर्निन्ये यमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामासतान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गोलताडितांश्चान्यां शृङ्गाभ्याञ्च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामासभूतले निपात्यप्रमथानीकम् अभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्ण महीतलः शृङ्गाभ्यां पर्वतानुश्चां शिक्षेपचननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यसीर्यत
लांगूलेना हतस्याब्धिः प्लावयामास सर्वतः धुतश्रृंग विभिन्नाश्च खंडम खंडम ययुर्घनाः श्वासानिलास्ताः शतसो निपेतुर्नभसोचलाः इति क्रोधसमाध्मातमापतन्तं महासुरं दृष्ट्वा सा चंडिका कोपं तद्वधाय तदाकरोत् साक्षत्वा तस्य वै पाशं तं बबन्ध महासुरं तत्याज माहिषं रोपं सोपि बद्धो महामृधे ततस्मुहो भवत्सद्यो यावत्तस्यांबिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिः अदृश्यत ततयेवासु पुरुषं देवी चिच्छेद सायकैः तं खड्गचर्मणा सार्धं ततः सोभून्महागजः करेण च महासिंहं तं चकरश जगर्ज्य च करशतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः ततैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चंडिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्दचासुरस्सोऽपि बलवीर्यमदोद्धतः विषाणाभ्याञ्च चिक्षेप चंडिकां प्रति भूधरान् साचतान् प्रहितांस्तेन चोर्णयन्ती शिरोत्करैः उवाच तं वदोद्धूतमुखरागाकुलाक्षरं देव्युवाच गर्जगर्जक्षणं मूढ मधु यावत्पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्यासुदेवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततस्सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षञ्च परञ्जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सहदिव्यैः महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः।